विद्महे रक्तनेत्राय धीमहि तन्नो ज्वरः प्रचोदयात्। ॐ भस्मायुधाय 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 विद्महे रक्तनेत्राय धीमहि तन्नो ज्वरः प्रचोदयात्। ॐ भस्मायुधाय
विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि
तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्। ॐ भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वररः प्रचोदयात्।